मोदिवर्यस्य यत् उद्देश्यं वर्तते, येन उपायेन अस्माकं भारतराष्ट्रं भारतीय ज्ञानपरम्परा अस्मान् सर्वान् विश्वगुरुत्वसम्मानं प्रदास्यति। मन्यः भवन्तः सर्वे जानन्ति, व्यासश्री परिवारस्य इयं महनीया यात्रा, ज्ञान प्रदीप प्रज्वालनात्मक यात्रा प्रायशः करोना कालात् प्रचलति। अद्य अस्माभिः अविच्छिन्न धारया 200 व्याख्यानानि समाप्य तृतीय पर्याये अस्माकं सर्वकारस्य या योजना वर्तते, तां योजनाम् उररीकृत्य एव पुनश्च 100 व्याख्यानानाम् उपस्थापनार्थम् एव अद्य अस्माभिः संकल्पः क्रियते। तत्र अस्माकं निरोधं स्वीकृत्य, प्रार्थनां स्वीकृत्य वस्तुतः योगी तुल्याः धन्याः संस्कृत मातुः प्रचारार्थं प्रसारार्थं पोषणार्थं बद्धादराः यत्र कुत्र सहायकाः वैदिक विश्वविद्यालयस्य महामान्याः कुलपतयः आचार्याः आगत्य आरभ्य आधुनिक परंपरां महनिया वार्ता सुना जाओ नहीं। हेलो मैंने सुना जाओ नहीं क्लियर। महनिया वार्ता वर्तते, तां वार्तां प्रचारयितुम् एव अयं प्रयासः कृतः। श्रूयते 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 श्रूयते। तर्हि अद्य तु अस्माकं कार्यक्रमस्य अयमेव नियमः यत् साक्षात् समयेनैव प्रारम्भं करिष्यामः, समयस्य अपचयं न करिष्यामः। एतदर्थं सर्वे विद्वांसः भारतात् बहिरपि अत्र निर्दिष्टे काले 4 एव सर्वे समवेताः भवन्ति। अस्तु, जानन्ति भवन्तः, अस्यापि 100 व्याख्यानस्य सभापतयः भवन्ति अस्माकं प्रिय गुरवः सर्वेषां आदर्शभूताः आचार्याः हरिकृष्ण शतपथी महोदयाः। ते समागताः सन्ति। अद्य स्वागतभाषणम् अस्माकं पुरस्तात् उपस्थापयिष्यन्ति। काव्यात्मकं स्वागतवाक्यम् आचार्याः प्रमोदचन्द्र मिश्रवर्याः अस्माकं विघ्नं दूरीकर्तुं कार्यस्य निर्विघ्न परिसमाप्त्यर्थं दुर्गाशरणरथ महोदय शृङ्गेरीतः एव वैदिकमङ्गलाचरणम् उपस्थापयिष्यन्ति। संयोजकत्वेन अस्माभिः संयुक्ताः सन्ति रायगंज विश्वविद्यालयस्य वरिष्ठाः शाब्दिकाः आचार्य प्रशांत कुमार महला महोदयाः। धन्यवादार्थं समागताः सन्ति अस्माकं महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य निर्देशकाः आचार्य उमाकान्त पंडा महोदयाः। इदानीम् अहं सर्वेषां पक्षतः भगवत्याः शारदाम्बिकायाः चरणतले अस्माकं प्रणति पुष्पाञ्जलिं प्रदाय दुर्गाशरणरथ महोदय मनोरुन्धे हेतु वैदिकमङ्गलवाक्येन कार्यक्रमस्य प्रारम्भं करिष्यन्ति। ततः प्रशान्त महला महोदयाः एव कार्यक्रमम् अग्रे सारयिष्यन्ति। अद्य मुख्यातिथित्वेन अस्माकं संयुक्ताः सन्ति आचार्य राणी सदाशिवमूर्ति महोदयाः, अपि च विषयोपस्थापकत्वेन सन्ति आचार्य किशोरचन्द्र पाढ़ी महोदय। किशोरचन्द्र पाढ़ी महोदय इदानीं दरभङ्गायां सन्ति। ते तु उक्तवन्तः यत् यदि नेट् प्रोब्लेम् भविष्यति तर्हि कदाचित् ते अहम् आगन्तुं न पारयामि, किन्तु इदानीं यावत् वाक्यलापो जातः ते आगमिष्यन्ति इति। अस्तु, तर्हि इदानीं कार्यक्रमस्य प्रारम्भार्थं दुर्गाशरणरथ महोदयं प्रार्थये वैदिकमङ्गलाचरणम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्ष्ये, मित्रस्य चक्षुषा समीक्षामहे। नमस्ते हरसे शोचिषे, नमस्ते अस्त्वर्चिषे, अन्याग्स्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यग्नो शिवो भव। नमस्ते अस्तु विद्युते, नमस्ते स्तनयित्नवे, नमस्ते भगवन्नस्तु यतसवः समीहसे।
यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो यन्नः पशुभ्यः सुमित्रयान आप ओषधयः सन्तु धर्मित्रयास्तस्मै सन्तु यो अस्मान् द्वेष्टियं च वयं द्विष्मः। हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः व्यासश्री ज्ञानदीप शतव्याख्यानमालायाः अयं भवति तृतीय भागः। अस्य भागस्य तृतीय भागस्य नाम वर्तते भारतीय ज्ञान परंपरा। अत्र चर्चासत्रे अस्माकं सभापतयः भवन्ति अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः भारतमातुः योग्यपुत्रेषु अन्यतमाः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः वाग्मिनः आचार्याः हरेकृष्ण सत्पथि महोदयाः येषाम् आशीर्वचनेन येषाम् आशीर्वादेन येषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति तेषाम् आचार्याणां चरणकमलयोः कार्यक्रमस्य प्रारम्भे अहं नतिततिः विनिवेदयामि। पुनश्च अपरे जे भवन्ति अस्माकम् आचार्याः साहित्यशास्त्रेषु कृतभरि परिश्रमाः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः येषां कण्ठे साक्षात् सरस्वती निवसति भवन्तः सर्वे जानन्ति। येषां काचित् विशिष्टा शैली वर्तते। अत्र उपस्थितेभ्यः सर्वेभ्यः ते श्लोकव्याजेन स्वागतं व्याहरन्ति इति हेतोः तेषाम् आचार्याणां गुरुचरणानां कार्यक्रमस्य प्रारम्भे प्रणतिततिः विनिवेदयामि। भवन्तः जानन्ति महत् सौभाग्यम् अद्य अस्माकं यत् अत्र मुख्य अतिथित्वेन अस्माभिः सह ये समुपस्थिताः सन्ति ते भवन्ति तिरुपतौ अवस्थितस्य श्री वेंकटेश्वर वैदिक विश्वविद्यालयस्य कुलपतयः आचार्याः राणी सदाशिवमूर्ति महोदयाः जे अद्य अत्र मुख्य अतिथिपदम् अलङ्कुर्वन्ति। तेषां व्यासश्री परिवार पक्षतः आदौ अहं स्वागतं करोमि। तेषां चरणकमलयोः प्रणतिततिः विनिवेदयामि। पुनश्च अद्य जे भवन्ति आधारपुरुषाः ते भवन्ति मम साक्षात् गुरवः व्याकरणादि शास्त्रेषु कृतभरि परिश्रमाः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः प्रचण्डाः वैयाकरणाः आचार्याः किशोरचन्द्र पाढी महोदयाः ते अद्य विषयम् उपस्थापयिष्यन्ति। तेषां विषय वर्तते भारतीय शिक्षानीतौ आधुनिक शिक्षानीतौ भारतीय ज्ञान परंपरा इति। अतः कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः तेषां स्वागतं करोमि अपि च तेषां चरणवन्दनं करोमि। पुनश्च भवन्तः यथा श्रुतवन्तः अस्य कार्यक्रमस्य उद्देश्यम् अस्माकं समन्वयक महोदयाः उपस्थापितवन्तः। ते भवन्ति छात्रवत्सलाः। ते सदैव छात्राणां कृते दत्तप्राणाः सन्ति। इदानीम् अस्माकं जातीय शिक्षानीतौ भारतीय ज्ञान परंपरा इति विषयः वर्तते। इति हेतोः छात्राणाम् अस्मिन् विषये यथा ज्ञानं वर्धेत् तदर्थं ते अद्य इमं विषयं चित्वा अत्र आमन्त्रितवन्तः आचार्यान् किशोरचन्द्र पाढी महोदयान्। तेषां ज्ञानप्रदानेन अस्माकं छात्राः समृद्धाः भविष्यन्ति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः कार्यक्रमस्य प्रारम्भे समन्वयक महोदयानां कृते साधुवादं विनिवेदयामि। अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं जे प्रति रविवासरं शृङ्गेरीतः वैदिकमङ्गलाचरणम् उपस्थापयन्ति ते भवन्ति अस्माकम् अनुजकल्पाः दुर्गाशरण रथ महोदयाः। तेषामपि अत्र कार्यक्रमे अहं साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि अद्य अस्माकम् अयं विषयः नूतनतया प्रारभ्यते इति हेतोः सर्वे आगच्छन्तु। वयं भारतीय ज्ञान परंपरा विषयं शृणुमः।
ततः प्राक् भवन्तः जानन्ति अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहर्तुम् अस्माकम् आचार्याः सन्नद्धाः सन्ति। आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ते आचार्याः अनुरुध्यन्ते कृपया अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतं कुर्वन्तु इति। आचार्याः। चतुर्मुख मुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः अध्यक्षपादाः उपस्थिताः विश्वविश्रुताः विद्वांसः अस्माकं सर्वेषां परमं सौभाग्यम् एवं भूतं किंचित् अनुष्ठानं व्यासश्री नामकं प्रति रविवासरं कमप्यभिनवं कार्यक्रमं विधाय सर्वेषां धरणिस्थितानां विदुषां मनसि कामपि अपूर्वाम् आनंद परंपरां जनयति। अद्य तथा कश्चित् नवीनः कार्यक्रमः संजायते। इतः पूर्वं केवलं काव्यानां कवीनां महतां विदुषां विषये महनीया आलोचना आसीत्। सम्प्रति विषयः परिवर्तितः भारतीय शिक्षानीतिं प्रति विदुषां दृष्टिः समायाता। अतः शिक्षानीति विषये भारतीय जीवन परंपरा ज्ञान परंपरा विषये अद्य आलोचना भविष्यति। तत्र अध्यक्षतां कुर्वन्ति अस्माकं सर्वेषां वन्दनीयाः विश्वविश्रुताः विद्वांसः आचार्याः कुलपतिप्रवराः प्रमुख प्रशासकाः हरे कृष्ण शतपथि महाभागाः येषां कृते स्वागतं कर्तुम् अस्माकं वचः नास्ति। जतः आभाणकं विश्वश्रुतं मनोज्ञं येषां बुधानां लसति प्रकामं सुस्वागतं स्वागतमत्र तेषाम् अध्यक्ष भूमौ लसतां बुधानाम् अध्यक्ष भूमौ लसतां बुधानाम् आचार्य हरे कृष्ण शतपथि महाभागानां विषये उच्यते आभाणकं विश्वश्रुतं मनोज्ञं येषां विषये एवं किंचित् आभाणकं वर्तते यत् विश्वविख्यातं हरे कृष्ण समो वाग्मी न भूतो न भविष्यति। एवं भूतं आभाणकं कदापि कस्यापि अस्माभिः न दृष्टं न च श्रुतं। केवलं एतत् न अपितु तेषां कंठतः यदा वयं प्रति रविवासरं शृणुमः तदा तु आश्चर्यसागरे निपतिताः भवामः। सौभाग्यमिदमस्माकं तादृशानां विबुधानां कृते अस्माभिरद्य स्वागतं क्रियते क्षीणवचसा जेतावत् अपूर्व प्रतिभावन्तः। अतः तेषां पुनरेकवारं स्वागतं क्रियते। आभाणकं विश्वश्रुतं मनोज्ञं येषां बुधानां लसति प्रकामं सुस्वागतं स्वागतमत्र तेषाम् अध्यक्ष भूमौ लसतां बुधानाम्। अत्र कार्यक्रमे मुख्यातिथिरूपेण विराजन्ते कुलपति प्रवराः राणी सदाशिवमूर्ति महाभागाः। तेषां वयं कार्यक्रम प्रारंभे सानन्दं स्वागतं कुर्मः। श्री सदाशिवमूर्तीनां राणी पूर्वतया सतां कौलपत्ये विलसतां स्वागतं शुद्धचेतसाम्। एवं भूतानां विद्वद्वराणां स्वागतम् अस्माभिः कृतम्। इतः परम् एतेषां कंठतः वयं श्रोष्यामः अपूर्वां भारतीम्। अद्य ये मुख्यवक्तारः सन्ति किशोरचन्द्र पाढी महाभागाः शब्दशास्त्रधुरीणाः
पाणिनिवंशस्य अद्भुताः अवताराः विचक्षण प्रतिभावन्तः एवं भूतानां विद्वद्वराणां वयमत्र स्वागतं कुर्मः। आधारपुरुषाणां किशोरचंद्र पाढ़ी महाभागानां प्रसिद्ध वैयाकरणानां किशोर पाढ़ी विदुषां शब्दशास्त्रविदां सतां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। अस्मिन् ज्ञानमण्डपे भारतीय शिक्षानीतौ भारतीय ज्ञान परंपरा कीदृशी अस्ति विषयस्मिन् ते एव भाषिष्यन्ते। वयं तेषां कण्ठतः अपूर्वां वाणीं श्रोष्यामः। पुनः अत्र यः कार्यक्रमः तत्र प्रचलति तत्र जे समन्वयनं कुर्वन्ति बुद्धेश्वर षडङ्गी महाभागाः येषां यः अमितः उत्साहः न केवलं उत्साहः अपितु अहोरात्र परिश्रमः तत्फलात् समग्र विश्वस्य संस्कृत विद्वांसः जागरिताः भवन्ति, एकत्रिताः भवन्ति। एकस्मिन् मण्डपे स्थित्वा समग्र देशस्य संस्कृत नीतिं विवेचयन्ति। अहो भाग्यं समन्वयकवर्ज्याणां बुद्धेश्वर षडङ्गिनां सादरं स्वागतं कुर्वे तेषां श्री ज्ञानमण्डपे। अयं ज्ञानमण्डपः तेषामेव अस्मिन् पीठे व्यासश्री पीठे तेषां वयं स्वागतं सुस्वागतं कुर्मः। अस्माकं संयोजकत्वेन विराजन्ते प्रशांत कुमार महला महोदयाः। संयोजकानां विदुषां च तेषां प्रशांत नाम्ना लसतां बुधानां सुस्वागतं स्वागतमत्र कुर्वे श्री व्यासपीठे ललिते मनोज्ञे। पुनश्च समग्र भारतवर्षस्य विद्वांसः अत्र एकत्रिताः भवन्ति। इत्यभ्यन्तरे 23 विद्वन्मणयः समागताः। क्रमशः वयं द्रक्ष्यामः प्रतिक्षणं वर्धते इयं संख्या, अतः संख्यातुं न शक्यते। तेषां सर्वेषां वयं स्वागतं कुर्मः। उपस्थितानां विदुषां समेषां नाना कलाकल्पनको विदानां सुस्वागतं स्वागतमत्र कुर्वे श्री व्यासपीठे ललिते मनोज्ञे। जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः धन्याः आचार्याः भवतां स्वागतवचनेन वयं सर्वे समृद्धाः इति हेतुः व्यासश्री परिवार पक्षतः भवतां चरणकमलैः पुनः एकवारं साधुवादं कृतज्ञतां प्रणतिगतिः विनिवेदयामि। इदानीम् अस्माकम् आचार्याः किशोरचंद्र पाढ़ी महोदयाः अत्र समागताः सन्ति। अद्य ते भवन्ति अस्माकम् आधारपुरुषाः येषां विषयः वर्तते भवन्तः सर्वे जानन्ति भारतीय ज्ञानपरम्परा। भारतीय शिक्षानीतौ भारतीय ज्ञानपरम्परा इति तेषां विषयः वर्तते। अतः आचार्याणाम् अत्र अभिवन्दनं करोमि, सादरं तेषां चरणकमलयोः प्रणमामि। अस्तु, भवन्तः जानन्ति अस्माकं कार्यक्रमस्य अयमेव नियमः। अस्माकं सभापतयः आचार्यः हरेकृष्ण सत्पथी महोदया अस्माकं समेषां कृते आशीर्वचनं दास्यन्ति। अपि च अस्य कार्यक्रमस्य किम् उद्देश्यं किं बीजम् अस्मिन् विषये ते उपस्थापयिष्यन्ति इति हेतोः आचार्याः अनुरुध्यन्ते भवन्तः आशीर्वचन पुरस्सरम् अस्य कार्यक्रमस्य रहस्यम् उद्देश्यं बीजम् अत्र उपस्थापयन्तु इति। आचार्याः। सर्वेभ्यः नमो नमः। व्यासश्री परिवारस्य ये अत्र सदस्याः शुभेच्छवः पृष्ठपोषकाः संग्रह न श्रूयते।
आशीर्वाद प्रदायकाः तरुणाः प्रवीणाश्च सदस्याः विद्वांसः उपस्थिताः तेभ्यः सर्वेभ्यः पुनरेकवारं कृतज्ञतां विनिवेद्य अद्यतनः यः विषयः अस्ति तद्विषये किञ्चित् श्रद्धाय अद्य ये आधारपुरुषाः मुख्यातिथयः सन्ति तेषां मुखकमलात् वयं किमपि श्रोष्यामः। इदानीं श्रूयते श्रीमन्तः? हाँ सर, सुना जाओ सर। श्रूयते इदानीं श्रूयते। अच्छा भवतु। भवन्तः सर्वे जानन्ति अद्य प्रभृति व्यासश्री अनुष्ठान पक्षतः यत् व्याख्यानं भविष्यति तत् किमपि नूतनम् अभिनवमेव भविष्यति। इतः पूर्वं बहूनि व्याख्यानानि बहुषु विषयेषु अस्माभिः समायोजितानि। अद्य प्रभृति या धारा प्रचलिष्यति सा धारा एव नित्य नूतना सदा अभिनवा एव भवति। सा धारा भवति अस्माकं जातीय शिक्षा नीतौ विंशति जातीय शिक्षा नीतौ भारतीय ज्ञान विज्ञान परंपरा अर्थात भारतीय जातीय शिक्षा नीते सफल क्रियान्वयनार्थम तथा अस्माकं शिक्षा नीते संपूर्णतया कार्यान्वयनार्थम भारतीय ज्ञान परंपरायाः का आवश्यकता विद्यते। भवन्तः सर्वे जानन्ति भारतीय जातीय शिक्षा नीति 2020 इत्यस्याः मुख्यं लक्ष्यं भवति यत् समग्रं भारतवर्षं सुपर नॉलेज सुपर पावर अर्थात अस्माकं ज्ञान विज्ञान क्षेत्रे सर्वश्रेष्ठ शक्ति रूपेण उपस्थापनमेव मुख्यं लक्ष्यं भवति। द्वितीयं लक्ष्यं भवति शिक्षा नीतेः प्रचलन द्वारा भारतवर्षं विश्वगुरु रूपेण समग्र विश्वे अस्माभिः उपस्थापनीयम्। एतदर्थं ज्ञान परंपरायाः प्रचारः प्रसारः अत्यन्तम् आवश्यकः भवति। यदि ज्ञान परंपरायाः पर्यालोचनं क्रियते तर्हि 18 विद्याः एव विद्यन्ते अस्माभिः ज्ञायते। यथा अङ्गानि वेदाश्चत्वारः मीमांसा न्याय विस्तरः धर्मशास्त्रं पुराणं च विद्या हेता 14 पुनश्च चतस्रः विद्याः तथा आयुर्वेदः धनुर्वेदः गान्धर्वश्चेति त्रयः अर्थशास्त्रं तथा प्रोक्तम्। विद्या 18 मताः परंपरानुसारेण 18 विद्याः किन्तु कदाचित् पुनः चतस्रूणां विद्यानां संयोगः अस्माभिः क्रियते इति आहत्य 22 विद्याः भवन्ति। यथा साहित्यं संगीतं चैव काव्यं चैव चतुर्विधं योगशास्त्रं तथैवं च विद्या 22 मता भवतु। 18 विद्याः भवन्तु वा 22 विद्याः भवन्तु। सर्वासां विद्यानां कथं सम्प्रति चर्चायाः आवश्यकता विद्यते और चर्चा कीदृशी भवेत्? इंटरडिसिप्लिनरी मल्टीडिसिप्लिनरी चर्चा वा स्टडी वा अनुसंधानं वा अध्ययनं भवेत्। अर्थात अस्माकं अंतर्विभागीय विषयाणां पारस्परिकम् अध्ययनं तुलनात्मकम् अध्ययनं बहुविभागीय विषयाणां तत्र पारस्परिक तुलनात्मकम् अध्ययनम् अनुसंधानं यदा क्रियेत तस्मिन् समये ज्ञान विज्ञान परंपरायाः प्रकृतम् उद्देश्यं विश्व दरबारे उपस्थापितं भवति। तदर्थमेव अद्य प्रभृति व्यासश्री परिवार पक्षतः नूतन धारायाः प्रवर्तनं क्रियते। इयं सर्वतो भावेन एका अभिनवा धारा भवति।
multidisciplinary, interdisciplinary study and research. द्वाविंशति विद्यासु एव कथम कथम कर्तुम अस्माभिः शक्यते. How can we strike a balance between the modern scientific knowledge and the ancient Indian knowledge system? तदेव अस्माकं मुख्यं लक्ष्यं भवेत्. वयं सर्वे आनन्दिताः. भवन्तः आदौ एव जानन्ति, आदौ एव भारतीय विद्यानां जहाँ विद्याः आगच्छन्ति ता भवन्ति अंगानि वेदाश्चत्वारः. अंगानि नाम षडंगानि, वेदाः नाम चत्वारः वेदाः. अद्य भवन्तः सर्वे जानन्ति अस्माकं कियत् सौभाग्यम्. अर्थात् जे मुख्यातिथि रूपेण विद्यन्ते. भवन्तः सर्वे जानन्ति वेदानां सर्वेषां चतुर्णां वेदानां संरक्षक रूपेण एकदा व्यासः आविर्बभूव. सः व्यासः स्वयं भगवान् एव. अद्य अस्माकं ये मुख्यातिथयः विद्यन्ते ते तु व्यासस्य प्रतिनिधिभूताः, वैदिक विश्वविद्यालयस्य संरक्षकाः, महामान्याः कुलपतयः श्री सदाशिव प्रोफेसर सदाशिव मूर्ति महोदयाः. अतः सदाशिव मूर्ति महोदयानाम् उपस्थितौ एव चतुर्णां वेदानाम् आभासः अस्माभिः एव प्राप्यते. सदाशिव मूर्ति महोदयाः भवन्तः अस्माकं सर्वेषां शुभाकाङ्क्षिणः, शुभाशीर्वाद प्रदायकः. भवन्तः व्यासस्य प्रतिनिधि स्वरूपः, व्यासश्री परिवारस्य भवन्तः एव मंगलदायकः, आशीर्वाददायकः. भवद्भ्यः अस्माकं सर्वेषां पक्षतः पुनरेकवारं वयं कृतज्ञतां धन्यवादं विनिवेदयामः. भवताम् आशीर्वादेन इयं धारा अग्रे प्रचलतु इति भगवतः वेंकटेश्वरस्य सविधे प्रार्थना. श्रोताः भवन्तः जानन्ति वेदांगानां विषय यदा आगच्छति तदा व्याकरण प्रमुखानां सर्वेषां षण्णां वेदांगानां जः भवति संरक्षकः, मुख्य संरक्षकः सः पाणिनिः अस्माकं दृष्टिपथम् आयाति. पाणिनिः न केवलं व्याकरणस्य, न केवलं शिक्षायाः, अपितु वेदांगान्तराणाम् अपि सः आसीत् एकः महान् प्रवर्तकः. अद्य अस्माकं सौभाग्यं प्रारंभिक पर्याये प्रसंगेऽस्मिन् शिक्षानीतौ भारतीय ज्ञान विज्ञान परंपरा इति विषयम् आधारीकृत्य जे स्वकीयं विशिष्टं व्याख्यानं प्रदास्यन्ति ते भवन्ति व्याकरण शास्त्रस्य, शिक्षा शास्त्रस्य तथा अन्येषां वेदांगानां जः प्रवर्तकः तादृशः जः पाणिनिः तस्य प्रतिनिधि स्वरूपः प्रोफेसर डॉक्टर किशोर चंद्र पाणि महोदयः. अद्य भवन्तः चिन्तयतु कियत् सौभाग्यम् अस्माकम्. अष्टादश विद्यासु वा द्वाविंशति विद्यासु जहाँ 10 विद्याः भवन्ति तासां 10 विद्यानां प्रतिनिधिरूपेण एकः व्यासः अपरः पाणिनिः अद्य उपस्थितः अस्ति अस्माकं अस्मिन् आलोचना सत्रे प्रथम पर्याये. अतः एतयोः आगमनेन, एतयोः आशीर्वादेन अस्माभिः नूतन धारायाः प्रवर्तनस्य परिकल्पना कृता. सा परिकल्पना अवश्यं सफला भविष्यति, साफल्यमण्डिता भविष्यति. अत्र कश्चन संदेहः नास्ति. पाणि महोदयेभ्यः अहमपि व्यासश्री परिवार पक्षतः बारंबारं कृतज्ञतां विनिवेदयामि. ये प्रवीणाः विद्वांसः सन्ति, येषाम् आशीर्वादेन इयं व्यासश्रीः सम्प्रति बहुनामेव व्याख्यानानाम् आलोचनाम् आयोजनं कृत्वा सम्प्रति नूतन अभिनवायाः धारायाः प्रवर्तनं करोति. तेभ्यः सर्वेभ्यः प्रवीणेभ्यः विद्वद्वरेभ्यः मम कार्तज्ञं विनिवेद्य ये तरुणाः, विद्यार्थिनः,
शिक्षार्थिनः माताराः सन्ति तेभ्यः सर्वे मम शुभकामनाः शुभाशीर्वादं विनिवेद्य विरमामि विस्तरात् धन्यवादाः नमस्काराः। वयं धन्याः कृतकृत्याः आचार्याः भवन्तः स्वल्प समयेन तत्र राष्ट्रिय शिक्षा नीतेः यत् लक्ष्यं वर्तते सुपर पावर ऑफ नॉलेज रूपेण समग्रे विश्वे भारतस्य प्रतिष्ठापनं विश्व गुरु रूपेण विश्व दरबारे भारतं प्रतिष्ठापनं इंटरडिसिप्लिनरी स्टडीज तुलनात्मकम् अध्ययनं मल्टीडिसिप्लिनरी स्टडीज एतद् भवति अस्माकं यत् लक्ष्यं भवति राष्ट्रिय शिक्षा नीतेः तत् सर्वं स्वल्पीयकालेन भवन्तः अस्माकं समीपे उपस्थापितवन्तः इति हेतोः अत्र उपस्थिताः सर्वे भवतां चरणकमलयोः प्रणतिततिः विनिवेदयन्ति इति हेतोः व्यासश्री परिवार पक्षतः अहं पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि इदानीं समयः सञ्जातः अद्य अस्माकं ये भवन्ति मुख्यातिथयः ते भवन्ति तिरुपतौ अवस्थितस्य श्री वेंकटेश्वर वैदिक विश्वविद्यालयस्य कुलपतयः आचार्याः रानी सदाशिवमूर्ति महोदयाः। इदानीम् आचार्याः अनुरुध्यन्ते ते कृपया विषयम् उपस्थापयन्तु इति। आचार्य धन्यवादाः। ब्रह्मेन्द्रवन्दित पदाम्बुज शङ्खपाणि श्रीमत्सुदर्शन सुशोभित दिव्यहस्त कारुण्यसागर मनोज्ञ सुपुण्यमूर्ते श्रीवेङ्कटेश मम देहि करावलम्बम्। आशावधिं न सहते भवतारणाशा लेशोऽपि नास्ति तव कीर्तनपाटवं मे भक्त्यैव तुष्यति भवानिति नौमि भक्त्या नीलाचलेश मम देहि करावलम्बम् नीलाचलेश मम देहि करावलम्बम्। अंतराय तिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवम् तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महा। सभा सरस्वत्यै नमः। अद्यतन महत्तर सभायाः अस्याः सभापतयः अस्माकं सर्वेषामपि आत्मीयाः मार्गदर्शकाः तत्र वाग्मी प्रपञ्चे सर्वप्रथमाः अग्रगण्याश्च श्रीमन्तः आचार्याः हरे कृष्ण शतपथि महाभागाः प्रणामाः। तदैव उच्छ्वास निश्वास भूत काव्य प्रपञ्चाः वर्तन्ते अस्माकम् अत्यन्तं मार्गदर्शकाः प्रीतमाश्च प्रमोदचन्द्र मिश्राः तेभ्यः अपि नमांसि भूयांसि। एवमेव अत्र विशिष्टं व्याख्यानं दातुं समागताः सन्ति वैयाकरणलोक अग्रगण्याः आचार्याः किशोरचन्द्र पाढी महाभागाः तेभ्यः अपि नमस्काराः। तथैव अद्यतन अत्यन्त विशिष्ट व्याख्यानमालारम्भ संकल्पदक्षाः संकल्पदीक्षिताश्च सन्ति समन्वयकर्तारः बुद्धेश्वर षडङ्गी महाभागाः तेभ्यः सादर नमस्काराः। तथैव सञ्चालकाः सन्ति प्रशांत कुमार महला महाभागाः तेषां कृते साभिनन्दन वन्दनानि। एवमेव ये दृश्यन्ते न दृश्यन्ते च परन्तु अत्र समुपस्थिताः सन्ति नभो मार्गस्थिताः वर्तन्ते सर्वेपि देवताः एव देववाणीं श्रुत्वा मोदं प्राप्तुं तथैव देववाणी उपासकाः देववाणी अनुरक्ताश्च सभ्याः वर्तन्ते तेभ्यः सर्वेभ्यः अपि नमस्काराः। इदानीं
महदिदं प्रमोदस्थानं किमर्थमिति चेत् महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषण केंद्र द्वारा तत्र तृतीय व्यासश्री ज्ञानदीप व्याख्यानमाला समारभ्यते। प्रतिव्याख्यानमालं 100 व्याख्यानानि विभान्ति। इदानीं तृतीय व्याख्यानमालायाः समारम्भः कृतः। तदपि तत्र भारतीय ज्ञान परंपरा विषयिणी व्याख्यानमाला इयं प्रमोदस्थानम्। अतः तत्र वस्तुतः वयं कालावधि बद्धाः इति कारणात् यद्यपि बहु समयः दत्तः मह्यं, तथापि पादोन पञ्चवादने अस्माकं मुख्यवक्तॄणां तावत् व्याख्यानं समारब्धव्यम् इति कारणात् केवलं 6 निमेषपर्यन्तमेव मया यद् वक्तुम् इष्यते तत् भवतां पुरतः उपस्थापयामि। ततोपि अधिकं न स्वीकरोमि। वस्तुतः भारतीय ज्ञान परंपरा नाम समग्र प्राचीन भारतीय शास्त्र काव्य साहित्य समुदायः। अत्र इदानीम् आधुनिकेषु उत्सुकता काचित् वर्तते। कीदृशी उत्सुकता इति चेत् तत्र प्राचीनकालेपि सैन्स् वर्तते इति। अहं सैन्स् इति न वदामि, विज्ञानधारा इत्येव कथयामि। अतः तयैव उत्सुकतया यत्र कुत्रापि एकं श्लोकम् अथवा एकं मन्त्रम् एकं वाक्यखण्डं वा स्वीकृत्य अत्र आधुनिकविज्ञानं कीदृशमस्ति इति दर्शयितुं प्रयत्नं कुर्वन्ति। तथापि न करणीयम्। कदाचित् प्राचीने काले अस्माकं कालगणनारीतिमनुसृत्य प्रायशः कोटिशः वत्सराणां पूर्वतोपि अस्माकं प्राचीनमहर्षयः अस्माकं कृते परमकृपालवः ते महत् विज्ञानम् अनुगृहीतवन्तः। तत् वेदरूपे एवमेव इतिहासरूपे पुराणरूपे शास्त्ररूपे काव्यरूपे एवमेव कलारूपे तथा नानारूपेषु तावत् शास्त्रविज्ञानं प्रदत्तवन्तः अस्माकं कृते। तस्मिन् शास्त्रविज्ञाने यथा अस्माकं मार्गदर्शकैः उक्तं हरे कृष्ण शतपथि महाभागैः तत्र विद्याः 18 इति कथयन्तु, विद्याः 22 इति कथयन्तु, विद्याः एव। किमर्थं विद्याः सामान्यजनात् दूरे स्थापयितुं कांश्चन जनान् वा सामान्यजनानां कल्याणार्थं वा इति चिन्तनीयम् अस्माभिः। तत्र सामान्यजनानां कल्याणं कथं भवितुमर्हति? यथा च विज्ञानस्य विनियोगः सामान्यजनजीवन उत्कर्षार्थं विनियुज्यते तदानीं तावत् तत्र अस्य ज्ञानपरम्परायाः अस्याः अथवा ज्ञानसमुदायस्यास्य वा उपयोगः तत्र वर्तते इति वक्तुं शक्यते। अत्र कीदृक् प्रकारः वर्तते इति चेत् यथा उक्तं गुरुभिः हरे कृष्ण शतपथि महाभागैः अंगानि वेदाश्चत्वारः मीमांसा न्यायविस्तरः पुराणं धर्मशास्त्रञ्च विद्याह्यता 14 इति उक्तं। तथैव अनन्तरं तत्र उपवेदाश्चत्वारः उक्ताः। तथोत्तरकाले अन्येपि विद्याविशेषाः तत्र योजिताः सन्ति। एवं रीत्या एतावदेव वा इति चेत् प्रायशः संहितापर्यन्तं यदि वयं स्वीकुर्मः तत्र 1130 संहिताः सन्ति। इदानीं केवलं 7 अथवा 11 संहिताः एव उपलभ्यन्ते वेदेषु। एवमेव 700 पाञ्चालीकलाः सन्ति, 64 कलाः वर्तन्ते। तथैव अनन्तरं 350 विज्ञानविशेषाः वर्तन्ते, विज्ञानशास्त्राणि 350 वर्तन्ते। एवं रीत्या नैकविध विचारेषु अस्माकं तदानीन्तन समाजस्य सुखजीवनार्थम् उपयुज्यमानाः विज्ञानविशेषाः
शतशः सहस्रशः वर्तन्ते त्रिकालाबाधिताः विज्ञानविशेषाः ते सर्वे तेषाम् अन्वयनम् आधुनिककाले कथं भवितुं शक्यते इति चेत् भारतीयज्ञानपरम्परार्थम् अत्र स्वीकृत व्रतं यत् वर्तते तादृक् व्रतविशेषैः प्रशंसनीयोऽयं विषयः बुद्धेश्वर षडङ्गि महाभागानां तत्र समन्वयने इदानीं 200 व्याख्यानानि जातानि तृतीयशतस्य आरम्भः इति न तु केवलं तेषां तत्र तुष्ट्यर्थं परन्तु भारतीयता पुष्ट्यर्थम् इदं सर्वमपि अतः तदर्थं तैः कृतभूरि परिश्रमैः तत्र व्यवह्रियते इति प्रशंसनीयः अयं व्रतविशेषः अस्माकं सर्वेषामपि अयं व्रतः भवेत् यदि वयं भारते वा विश्वे वा पश्यामः एतादृक् व्याख्यानमाला निर्वहणम् एवं 200 व्याख्यानानां निर्वहणमिति अपूर्वः अयं विषयः अतः अयमपि एकः विशिष्टविषयः मार्गदर्शकाः तत्र हरे कृष्ण शतपथि महाभागाः एवमेव तत्र एते सन्ति प्रमोदचन्द्र मिश्राः अन्ये सर्वेपि विद्वत् वरेण्याः तत्र अर्जुनवत् इदानीं समराङ्गणे वर्तते बुद्धेश्वर षडङ्गि महाभागाः किं वा वक्तव्यं वैभवम् अस्माकं भाग्यम् अस्माकम् अतस्तावत् शुभङ्करं भवेत् एतत् सर्वमपि शुभकरं भवेत् एवम् अस्माकं सर्वेषां विकासार्थं भवेत् इति तत्र आशय तत्र कदा अग्रे सारयन्तु सभामिति सर्वान् अभिनन्द्य विरमामि विस्तरात् मह्यमिमम् अवकाशं दत्तवद्भ्यः ज्येष्ठेभ्यः सर्वेभ्यः अपि प्रणामाः ओं नमो वेङ्कटेशाय सर कदाचित् भवतां पंचनिमिषात् नाट्यशास्त्रस्य उपरि भारतज्ञान परवर्तिनी पर्याये कदाचित् भवन्तः अवश्यं यदा समयं दास्यन्ति तदा एव करिष्यामि भवतां मुखारविना नाट्यशास्त्रम् उररिकृत्य वयं श्रोतुम् इच्छामि अवश्यं अवश्यं सर धन्यवादः प्रणामः अस्तु वयं कृतकृत्याः आचार्याः भवन्तः स्वल्प समयेन अत्र विद्या तत्र 18 विद्या भवन्तु अथवा 22 विद्याः भवन्तु परन्तु विद्या साधारण जनानां कल्याणाय भवन्तु इति भवन्तः अत्र उपस्थापितवन्तः तत्र 64 कला विषये 350 विज्ञानानि वर्तन्ते अत्र भारतीय ज्ञानपरम्परायाः बह्व्यः शाखाः अत्र विराजन्ते तत्र कथं गवेषणा भविष्यति अस्मिन् विषये वयम् अग्रे गत्वा शृण्मः राष्ट्रिय शिक्षा नीतौ तत्र एकक्षणम् आमां तत्र सभायाः अनुमत्या तत्र मम अन्यः कश्चन समावेशः अस्ति 5:00 विश्वविद्यालये अतः इदानीं गृहात् प्रस्थास्यामि तत्र सर्वेभ्यः धन्यवादान् समर्प्य विरमामि नमस्कारः अस्तु भवतां कृते व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि भवन्तः स्वल्पीयकालेन एव तत्र विषयम् उपस्थापितवन्तः अस्माकं गवेषकाणां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः तर्हि वयम् इदानीं प्रकृतम् अनुसरामः अत्र मम साक्षात् गुरवः सन्ति अत्र रघुनाथ पण्डा महोदयाः अपि मम साक्षात् गुरवः ते अत्र मां सूचितवन्तः दरबार शब्दस्य विषये अहं कृतकृत्याः आचार्याः परवर्तीकाले अवश्यमेव मनसि धारयिष्यामि अस्तु इदानीं विराजन्ते अद्य ते भवन्ति नैकेषु शास्त्रेषु कृतभरि परिश्रमाः व्याकरणशास्त्रे विशेषतः कृतभरि परिश्रमाः अस्माकम् आचार्याः किशोरचन्द्र पाढी महोदयाः तेषाम् अद्य विषयः वर्तते राष्ट्रिय शिक्षानीतौ भारतीय ज्ञान परम्परा इदानीम् आचार्याः अनुरुध्यन्ते भवन्तः कृपया भवतां विषयम् उपस्थापयन्तु इति आचार्यः अनम्यूट करो सर वाचालं पंगं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् परमसम्माननीयाः अद्यतन कार्यक्रमस्य अध्यक्षाः तथा तिरुपतिस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिचराः
महान्तः साहित्यिकाः आचार्य हरे कृष्ण शतपथी महोदयाः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य अध्यक्षतराः आशु कवयः आचार्य प्रमोद कुमार मिश्र महोदयाः तिरुपतिस्थस्य वैदिक विश्वविद्यालयस्य कुलपतयः तथा महान्तः साहित्यिकाः डॉक्टर राणी सदाशिव मूर्ति महोदयाः अस्य कार्यक्रमस्य समन्वयकाः आचार्य बुद्धेश्वर षडंगी महोदयाः अस्य कार्यक्रमस्य संयोजकाः आचार्य प्रशांत किशोर कुमार मोहला महोदयाः समुपस्थिताः सर्वे विद्वांसः सर्वाः विदुष्यः शोध छात्राः छात्राश्च इदं महद्भागधेयं यत् व्यासश्री परिवार पक्षतः बहुकालादारभ्य अयं कार्यक्रमः प्रचलति। ज्ञान प्रदीप व्याख्यानमालायाः इदं तृतीयं चरणं भवति। अत्र नूतनतया भारतीय ज्ञान परंपरां समाश्रित्य अयं कार्यक्रमः प्रचलिष्यति। अद्य तु प्रारम्भः दिवसः। तत्र आलोचना प्रसंगे अध्यक्ष महोदयैः उक्तं यत् 18 विद्याः सन्ति अथवा 22 विद्याः सन्ति भारतीय ज्ञान परंपरायाम् एतेषां विद्यानां चर्चा प्रचलति। यद्यपि अद्य प्रथम दिवसः भवति, इदं प्रथमं व्याख्यानं भवति। अतएव एतासां विद्यानां विषये किंचित् धारणा अत्र यथा भविष्यति तदर्थम् अहं चेष्टे भवतु। भारतीय ज्ञान परंपरा अद्वितीया आसीत्। यं परंपरा ज्ञानस्य प्रज्ञायाः प्रतीकभूता। अत्र ज्ञान विज्ञानयोः लौकिक पारलौकिकयोः कर्म धर्मयोः भोग त्यागयोः अद्भुत समन्वयो दृश्यते। सर सर म्यूट ହେଇଯାଇଛନ୍ତି। सर सुना जाउनी आपनकर म्यूट अछि सर आपनकर। हेलो श्रूयते? हां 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 सर हां माम श्रूयते। ऋग्वेद कालात् श्रूयते। ऋग्वेद कालात् एव शिक्षा प्रणाली जीवनस्य नैतिक भौतिक आध्यात्मिक बौद्धिक मूल्यस्य उपरि आधारिता आसीत्। तेन विनम्रता सत्यता अनुशासनम् आत्मनिर्भरता समानता च प्राप्यते स्म अस्माभिः। भारतीय ज्ञान परंपरा सर्वश्रेष्ठा आसीत् इति नास्ति सन्देहः। धर्म अर्थ काम मोक्षादि चतुर्वर्ग फल प्राप्ति भवति अस्याः चरमं लक्ष्यम्। संपूर्ण व्यक्तित्वस्य विकासो भवति भारतीय ज्ञान परंपरायाः उद्देश्यम्। भारतीय ज्ञान परंपरानुसारेण कर्म तदेव भवति यत् बन्धनात् मुक्तं करोति। सा एव विद्या भवति या मुक्तेः मार्गं प्रदर्शयति।
भारतीय ज्ञान परंपरायाः समृद्ध विचार परंपरायाः आलोके राष्ट्रीय शिक्षा नीतिः 2020 प्रस्तुता विद्यते। भारतीय भाषाणाम् उपरि गुरुत्वं प्रदत्तम् अस्माकं समस्तम् अपि प्राचीन साहित्यं यथा रामायणं महाभारतं पुराणानि दर्शनग्रन्थाः स्मृतिग्रन्थाः काव्यानि नाटकानि गद्य नीति आख्यान ग्रन्थाः संस्कृत भाषया विलिखिताः सन्ति। गणितं ज्योतिषं अलंकार शास्त्रं छन्दः शास्त्रं नीतिशास्त्रं वास्तुशास्त्रं चिकित्साशास्त्रं अर्थशास्त्रं राजनीतिशास्त्रम् अपि संस्कृत भाषया विरचितानि सन्ति। मंत्रविज्ञानं तंत्रविज्ञानं यंत्रविज्ञानं योगविज्ञानं चिकित्साविज्ञानं पदार्थविज्ञानं रसायनविज्ञानं भाषाविज्ञानं सर्वम् अपि विज्ञानं संस्कृत भाषया प्रणीतम्। भरद्वाजस्य व्योमयान विज्ञानं कणादस्य परमाणु विज्ञानं गौतमस्य तर्कविद्या आर्यभट्टस्य खगोल विज्ञानं नागार्जुनस्य रसायन विज्ञानम् इत्यादीनि नैकानि विज्ञानानि भारतीय ज्ञान परंपरायाः चरम उत्कर्षतां प्रतिपादयन्ति। अधुना वेदातादभ्य साहित्य शास्त्रं प्रति याः विद्याः सन्ति तासां विषये किञ्चित् चर्चा अस्माभिः करिष्यते। आदौ आगच्छति वेदः। आर्यधर्मस्य आर्यदर्शनस्य च जीवनं वेदाः सन्ति। भारतीय संस्कृतिः सभ्यता च वेदान् आधृत्य विराजिते। भारतीय विचारधारायाः दृढ्यानयं विश्वासः यत् वेदतत्त्वज्ञः एव ब्रह्म जानाति। अतएव उच्यते वेदशास्त्रार्थ तत्त्वज्ञो यत्र कुत्राश्रमेव सन् इहैव लोके तिष्ठन् स ब्रह्म भूयाय कल्प्यते। वेदः भारतीयानाम् आद्यः धर्मग्रन्थः। धर्मं जिज्ञासमानानां प्रमाणं परमं श्रुतिः इति उच्यते। तत्र चत्वारः वेदाः सन्ति। आदौ आगच्छति ऋग्वेदः। ऋग्वेदः भवति भारतीयानां प्रथमः ग्रन्थः। ऋग्वेदः धार्मिक मंत्राणाम् एको महान् निधिः। वेदस्य मंत्रभागः संहिता उच्यते। ऋग्वेद संहिता विश्ववाङ्मयस्य प्रथमो ग्रन्थः। ब्राह्मण साहित्यं विशालं व्यापकं च वर्तते। इदं साहित्यं गद्यात्मकम्। अतएव मंत्र ब्राह्मणयोः वेदनामध्येयम् इति उक्तम् अस्ति। ततः द्वितीयः वेदः भवति यजुर्वेदः। अत्र सर्ववेदानां यागयज्ञादीनां वर्णनं विहितम्। यत्र यज्ञभागादि क्रियाकलापानुरोधेन मन्त्राणां निवेशो वर्तते स यजुर्वेदः। स च द्विविधः शुक्लयजुर्वेदः कृष्णयजुर्वेदः। तृतीयः वेदः भवति सामवेदः। यत्र गीतिरूपमन्त्राः विद्यन्ते स उपासना काण्डपरो वेदः सामवेदः इति कथ्यते। सामसंहिता परम गौरवशालिनी संहिता आसीत्। सामानि यो वेत्ति स वेदतत्त्वम् इति बृहद्देवतायाम् उक्तम् अस्ति। वेदानां सामवेदोऽस्मि इति गीतायाम् अपि उक्तम् अस्ति। अतएव सामवेदस्य किम् उद्देश्यम् तर्हि ज्ञानपूर्वकम् उपासनं भवति सामवेदस्य उद्देश्यम्। ततः चतुर्थः वेदः भवति अथर्ववेदः। अथर्ववेदः बहुल विशिष्टतां विदधाति।
अथर्ववेदः राजनीति तंत्र कृषि वाणिज्य समाजशास्त्रादीनि तत्त्वानि विविनक्ति। अत्र आयुर्वेदस्य अधिकतया वर्णनं दृश्यते। यज्ञस्य उपयोगिता वर्णिता, पर्यावरण विषये अपि वर्णनम् उपलभ्यते अथर्ववेदे। वैदिक वाङ्मये आरण्यकं नाम साहित्यम् अपि मह्यः वर्तते। तत्र आध्यात्मिक तथ्यानां मीमांसा विहिता। आत्मतत्व विचारः अस्य प्रमुख विषयो भवति। विशेषतः प्राणविद्यायाः वैशिष्ट्यं प्रतिपादितम् आरण्यके। ततः विचार्यते उपनिषद साहित्य विषय। उपनिषदः पराविद्या ब्रह्म विद्या इति पदेन व्यवह्रियन्ते। भारतीय ज्ञान परंपरायां त्रयः प्रस्थान ग्रंथाः सन्ति। मानव जीवनस्य चरमं लक्ष्यं तत्प्राप्ति साधनं च उपदिशन्ति। भारतीय विचार शास्त्रस्य उपनिषदः प्रस्थानत्रयां प्रथमस्थानत्वम् अस्ति। श्रीमद् भगवत गीता द्वितीयं प्रस्थानम्, बादरायण व्यास प्रणीतं ब्रह्मसूत्रं तृतीय प्रस्थानम् अस्ति। वस्तुतः उपनिषदः भारतीय अध्यात्म साहित्यस्य परम भास्वराणि रत्नानि सन्ति इति नास्ति संदेहः। वैदिक वाङ्मये तदानीन्तन समयस्य भौगोलिक स्थितिः, आर्याणाम् आवासस्थानं, सामाजिकम् आर्थिकं राजनीतिकं धार्मिकं च जीवनम् इत्यादयो विषयाः अपि वर्णिताः सन्ति। रवि शशि व्योमो भूमि प्रभृति तत्त्वानां ज्ञानं प्राप्यते। समुद्र नदी पर्वत वनादीनाम् उपादेयता अपि वेदे वर्णिता विद्यते। तेषां समये जनाः समुद्रयात्रां कुर्वन् तेषां सविधे महान्ति जलयानानि अपि आसन् इत्यस्मिन् विषये विचारो विहितः। तदनन्तरम् आगच्छति वेदाङ्गानि। वैदिक युगस्य उत्तरार्धभागे वेदाङ्गानां निर्माणं सञ्जातम्। शिक्षा, कल्पः, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषं च इति षड्वेदाङ्गानि। अंग्यते ज्ञायते अनेन इति अंगम् इति व्युत्पत्त्या उपकारकम् इत्यर्थः। वेदार्थ अवबोधनाय वेदाङ्गानाम् अपेक्षा वर्तते। वेदार्थ ज्ञानाय सहायकत्वात् तेषाम् उपकारकत्वं स्पष्टम् एव वर्तते। आदौ शिक्षा। वेदमन्त्राणाम् उच्चारण प्रयोजनेन शिक्षायाः उपयोगो वर्तते। स्वरवर्णादीनाम् उच्चारणं कथं करणीयम् इति विषये शिक्षा अस्मान् उपदिशति। स्वर वर्णादि उच्चारण प्रकारो यत्र शिक्ष्यते उपदिश्यते सा शिक्षा इति सायणेन ऋग्वेद भाष्य भूमिकायाम् उक्तम् अस्ति। ततः कल्पः। वेद विहितानां कर्माणां क्रमपूर्वकं व्यवस्थापनं कल्पशास्त्रे कल्पितम्। कल्पसूत्राणि चतुर्विधानि सन्ति। श्रौत्रसूत्रं, गृह्यसूत्रं, धर्मसूत्रं, शूल्यसूत्रं। श्रौत्रसूत्रे श्रौत्राग्नियज्ञानां क्रमबद्धं वर्णनं विद्यते। गृह्यसूत्रे उपनयन विवाह श्राद्धादि संस्काराणां विस्तृतं वर्णनं प्रदत्तम्। धर्मसूत्रे चतुर्णां वर्णानाम् आश्रमाणां राज्ञां च कर्तव्यानि निर्दिष्टानि सन्ति। शूल्यसूत्रं वेद निर्माण प्रकारं प्रतिपादयति। वेदी निर्माण प्रकारं प्रतिपादयति। ततः आगच्छति व्याकरणं। वेदानां रक्षकत्वात् व्याकरणं श्रेष्ठम् अङ्गं भवति। व्याकरणं वेदस्य मुखत्वेन स्मृतम्।
मुखम व्याकरणम स्मृतम। भारते व्याकरण शास्त्रस्य अवतारः अति प्राचीनः। भारते अनेके वैयाकरणाः बभूवुः। साम्प्रतं पाणिनीयं व्याकरणम् एव प्राप्यते। अष्टाध्यायी ग्रन्थे वैज्ञानिक पद्धत्या व्याकरणं प्रतिपादितं, शब्दानाम् अनुशासनं विहितं। तत्र लौकिकं वैदिकम् उभयविधं व्याकरणम् आम्नातं। तथा निरुक्तं निरुच्यते निःशेषेण उपदिश्यते। तदर्थ अवबोधनाय पदजातं यत्र तन्निरुक्तम् इति उच्यते। वैदिक पदानां व्युत्पादनं भवति निरुक्तस्य विषयः। भाषाशास्त्र दृष्ट्या निरुक्तम् अनुपमं रत्नं विद्यते। तथा छन्दः वेदाः सन्ति छन्दोबद्धाः, अतः तेषाम् उच्चारणाय छन्दोज्ञानम् आवश्यकम्। कात्यायनेन उक्तं यो ह वा अविदिष्टार्षये छन्दो दैवत ब्राह्मणेन मन्त्रेण जाजयति वा अध्यापयति वा स्थानं वर्च्छति इति उक्तम्। ततः इति ज्योतिषम् ज्योतिषम् कालविधानशास्त्रम्। केचन यज्ञाः तिथि मास पक्ष नक्षत्र परकाः सन्ति। एतेषां निर्णयार्थं ज्योतिषशास्त्रम् अपेक्षते। वैदिक साहित्यं शुद्धतः धार्मिकं भवति एवं लौकिक तत्त्वानां बीजं समाहितम् अस्ति। लौकिक संस्कृत साहित्ये महाकाव्य, पुराण, गद्य काव्य, नाटक, अलंकार शास्त्र, दर्शन, सूत्र, विधि, नियम, कला, वास्तुशास्त्र, आयुर्वेद, धनुर्वेद, गणित, उद्योग संबंधित ग्रंथाः समुपलभ्यन्ते। विभिन्न विद्यानां शाखाः प्राप्यन्ते। भारतीय ज्ञान परंपरायां दर्शन शास्त्रस्य अस्ति महत् वैशिष्ट्यम्। दर्शन शास्त्रं भवति भारतस्य निधिः। परम पुरुषार्थ प्राप्तिः दार्शनिक ज्ञानेन भवति। अतः गीतायाम् उक्तं किं कर्म किं अकर्मेति कवयोऽपि अत्र मोहिताः। दुःखानां निवृत्तिपूर्वकं मोक्ष प्राप्तिः भवति। एतेषां दर्शनानां चरमं लक्ष्यम्। आस्तिक नास्तिक भेदेन दर्शनं विविधं। तत्र षड् आस्तिक दर्शनानि सन्ति। यथा मीमांसो वेदान्ताख्यानि षड् दर्शनानि। तर्हि आदौ विचार्यते किं तावत् मीमांसा दर्शनम्। मीमांसा दर्शनं प्रधानतया धर्मस्य एव विवेचनं करोति। अथातो धर्म जिज्ञासा इति जैमिनिः ब्रवीति। यतो अभ्युदय निःश्रेयस सिद्धिः सधर्मः इति धर्मलक्षणं प्रोक्तम्। लौकिक कल्याणाय मोक्षश्च प्राप्तये साधनं भवति धर्मः। मीमांसा शास्त्रस्य परमं लक्ष्यं भवति स्वर्ग प्राप्तिः। वेदस्य प्रामाण्य स्थापनं मीमांसायाः कार्यं भवति। ततः किं तावत् न्याय दर्शनम्। भारतीय दर्शन साहित्यस्य प्रवेशद्वारं भवति न्यायशास्त्रम्। न्यायदर्शनं न्यायं प्रतिपादयति। विभिन्न प्रमाणानां साहाय्येन वस्तुतत्त्वस्य परीक्षणं न्यायः। प्रमाणैः अर्थपरीक्षणं न्यायः इति वात्स्यायनः कथयति। प्रमाणानि समाश्रित्य प्रमेयाणां विचारणम् अस्य प्रधानम् उद्देश्यम्। दुःख निवर्तन पुरस्सरं मोक्ष मार्गं निर्दिशति दर्शनम् इदम्। ततः आगच्छति वैशेषिक दर्शनम्।
काणादम पाणिनीयं च सर्वशास्त्रोपकारकम् इति उक्तिरस्ति। अस्मिन् दर्शने प्रमेयाणां विचारस्य प्राधान्यं वर्तते। वैशेषिके सप्त पदार्थाः स्वीकृताः। अस्य दर्शनस्य महत्वपूर्णं वस्तु भवति पदार्थानां वर्गीकरणं परमाणुवादश्च। ततः आगच्छति सांख्य दर्शनम्। संख्या शब्दः अत्र ज्ञानपरः। संख्यामधिकृत्य प्रवृत्तं शास्त्रं सांख्यम् इति अभिधीयते। सांख्य दर्शनं पंचविंशति तत्वानि मन्यते। एतेषां पंचविंशति तत्वानां ज्ञानेन मानवः दुःखिभ्यः मुक्तो भवति। सत्कार्यवादः वा परिणामवादः सांख्यस्य एव सिद्धान्तः। सांख्य दर्शनं द्वैतवादी। तद्दृष्ट्या प्रकृतिः पुरुषश्च नित्यः पदार्थः। दुःखानाम् आत्यन्तिकी निवृत्तिरेव अपवर्गः मुक्तिः इति सांख्य दर्शनस्य सिद्धान्तः। ततः आलोच्यते योगदर्शनं। योगेनैव मानवस्य चित्तं निर्मलं शुद्धं स्थिरं च भवति। उच्यते नास्ति योग समं बलम्। सांख्य योगौ न पृथक् पृथक्। सांख्ये ये सिद्धान्ताः वर्णिताः सन्ति तेषां प्रयोगः योगे कृत विद्यते। योगदर्शनं सांख्य प्रतिपादनात् सिद्धान्तात् क्रियायां परिणमयति। तथा वेदांत दर्शनम्। वैदिक दर्शनेषु वेदांत दर्शनस्य स्थानम् अतीव महत्वपूर्णम्। वेदांतो नाम उपनिषद प्रमाणम्। वेदांत साहित्यं विपुलम् अस्ति। अद्वैत परकं साहित्यं स्वयं विशालं वर्तते। रामानुज मध्व निम्बार्क वल्लभ प्रभृति आचार्याणां साहित्यं यदा वेदान्ते अंतर्भूतं क्रियते तदा वेदांत दर्शनस्य भण्डागारः अति महान् संजातः। वेदान्ते मुख्यतः द्वैतम् अद्वैतं च इति मतद्वयं दृश्यते। तत्र अन्यानि यानि मतानि सन्ति तेषाम् अनयोः द्वयोः मध्ये यत्र कुत्रापि समावेशो भवति। अद्वैतवादिनः ब्रह्मणः अतिरिक्तं न किञ्चित् अस्ति इति ब्रह्म अद्वैतवादं स्थापयन्ति। द्वैतस्तु ब्रह्म जीव जगतां पारस्परिक भेदं प्रतिपादयन्ति। नास्तिक दर्शनं। त्रीणि नास्तिक दर्शनानि चार्वाक दर्शनं, जैन दर्शनं, बौद्ध दर्शनं। चार्वाक मते अयं संसारः एव आत्मनः क्रीडास्थलं। नास्ति परलोकः। इदं शरीरम् एव आत्मा, मरणम् एव मुक्तिः। अतएव उच्यते यावत् जीवेत् सुखं जीवेत्, ऋणं कृत्वा दुःखं घृतं पिबेत्। जैन दर्शनम्। जैन दर्शनं प्रधानतः आचार विचाराणां प्रतिपादकं परिपोषकं च दर्शनम्। जैनाः स्वकीयान् 24 महापुरुषाणां तीर्थंकर इत्यनेन सम्मानेन सम्मानयन्ति। जैन दर्शनं त्रीणि मुख्य साधनानि प्रतिपादयति। सम्यक् दर्शनं, सम्यक् ज्ञानं, सम्यक् चारित्रम् इति। बौद्ध दर्शनम्। अस्य दर्शनस्य प्रवर्तकः गौतम बुद्धः। दुःखानि केन प्रकारेण विनष्टानि स्युः इत्यत्रैव स विचारयामास। चत्वारि आर्यसत्तानि सांसारिकं जीवनं दुःखाकीर्णम् अस्ति। दुःखानि सन्ति कारणजन्यानि। दुःखानां विनाशः सम्भवः अस्ति। दुःखानां विनाशोपायः। बौद्ध धर्मस्य उपदेशाः पिट्टकत्रये उपनिबद्धाः यथा सूत पिट्टक, अभिधम पिट्टक, विनय पिट्टक इति। ततः विचार्यते स्मृतिशास्त्र विषये। धर्मसूत्राणि
प्राक्तनानां धर्माणां व्याख्यान रूपाणि सन्ति। सर्वे सूत्रकाराः स्मृतिकाराश्च वेदमेव धर्मस्य आदिमूलं मन्यन्ते। परं ये धर्माः प्रत्यक्षत्वेन वेदेषु न प्राप्यन्ते तेषां मूलं वेदविदां स्मृतौ शीले च मार्ग्यन्ते। धर्मविदः धर्मं चतुर्षु भागेषु विभजन्ते, यथा साधारण धर्मः, विशेष धर्मः, असाधारण धर्मः, आपद धर्मः। तत्र समय अस्ति न वा बुधेश्वरः पंचनिवेशः। अस्तु, साधारण धर्म दान तपो यज्ञ भेदेन त्रिविधः स्मृतः। दानं त्रिविधं, तपः त्रिविधं, अष्टादश यज्ञाः। दान तपो यज्ञानां संख्यायाः संकलनेन चतुर्विंशति भेदाः संजायन्ते। सनातन धर्मस्य इदं साधारणं स्वरूपं सर्वलोक कल्याणकारकं महत्वं निदधाति। विशेषो धर्म भवति अधिकार विशेषाणां कृते पुरुषस्य कृते पुरुष धर्मः, नार्यः कृते नारी धर्मः, गृहस्थस्य कृते प्रवृत्ति धर्मः, सन्यासीनां कृते निवृत्ति धर्मः। असाधारण धर्मार्थं विशेष योग शक्तिः आत्मबलं च अपेक्ष्यते। साधारणः जनाः तद अधिकारिणो भवितुं नार्हन्ति। विश्वामित्र द्रौपदी प्रभृतयोः विरलाः जनाः तद अधिकारिणः पुरा अजनिषत। आपद्धर्मः भावप्रधानः। विपत्ति निपत्य जीवः स्वं मुख्यम् उद्देश्यं पातुं चेत् पापम् आपद्धर्मत्वेन मत्वा आचरति, तदा स न पाकभाग भवति। ततः आलोच्यते पुराणानि। भारतीय धर्मस्य मूलाधारः पुराण साहित्यं वर्तते। श्री व्यास प्रणीतेभ्यः पुराणेभ्यः संस्कृति सदाचारादि विषयाणां ज्ञानं प्राप्यते। भारतीय ज्ञान परंपरायां पुराणानां यद् ज्ञानं तद् नितरां महत्वपूर्णम् उच्यते, महत्वयुक्तम् अपि वर्तते। पुराणानि भारतीय इतिहासस्य महानिधिभूताः सन्ति। अष्टादश पुराणानि सन्ति। मद्वयं भद्वयं चैव व्रत्रयं च वचतुष्टयम् इति एवं प्रकारेण उक्तम् अस्ति। तत्र पुराणानि सन्ति महत्वपूर्ण ग्रन्थाः। तेषां महत्वं वीक्ष्य भागवतं भणति। इतिहास पुराणं च पंचम वेद उच्यते इति। ततः उच्यते यतो हि समयः सञ्जातः अतएव अति संक्षेपेण उच्यते। महाकाव्यानि। रामायणं प्रथमं महाकाव्यम् अस्ति। रामायण महाकाव्यं गौरवं गाहते। काव्यमिदं मानव जीवनस्य व्याख्यानम् अस्ति। नीतिशास्त्रस्य, अर्थशास्त्रस्य, अध्यात्मशास्त्रस्य च समन्वयो दृश्यते रामायणे। सदाचार धर्म प्रदर्शन परम अद्भुतं सरसं धर्मशास्त्रं समुपलभ्यते। मानव मानसगत भावानां चारुता विलसति रामायणे। भारतस्य अमूल्य निधिरस्ति। क्वचित् दार्शनिक चिन्ताधारा, क्वचित् मनोविज्ञानस्य प्रतिछविः, आयुर्वेदस्य महत्वं, विज्ञानस्य वैभवम् एवं च अन्यान्य विषयाणां प्रभा समुद्दीप्यते रामायणे। रामायणस्य शिक्षाः दिशि दिशि प्रचारिताः। लक्ष्मण भरतादीनां विशुद्धं भातृप्रेम, कौसल्यादि मातॄणाम् अनाविल स्नेहातिरेकं, हनुमतः भक्ति वैलक्षणं, सुग्रीवादीनाम् अकपटं सौख्यम् एवं महता आडम्बरेण वर्णितं रामायणे। ततः आलोच्यते महाभारतम्। श्री वेदव्यास प्रणीतं महाभारतं प्रमुखं महाकाव्यम् अस्ति। भारतस्य अनुपमः धार्मिक, पौराणिक, ऐतिहासिक, दार्शनिक ग्रन्थ भवति महाभारतम्। विश्वस्य
विस्तृतं महाकाव्यं काव्यमिदं पंचमवेदः नाम्ना प्रसिद्धं महाभारतं तु विश्वकोशरूपम् अस्ति। महाभारते राजधर्म विषयः सविस्तरं वर्णितः। राजनीतेः नेतारं प्रति महाभारतं महनीयम् आदर्शम् उपस्थापयति। अस्मिन् काव्ये न्याय, शिक्षा, चिकित्सा, ज्योतिष, युद्धनीति, योगशास्त्र, अर्थशास्त्र, वास्तुशास्त्र, कामशास्त्र, खगोल विद्या, धर्मशास्त्रादयो विषयाः महताडम्बरेण चर्चिताः। कालिदास, अश्वघोष, भास, भवभूति, बाणभट्ट, भारवी, माघ, श्रीहर्ष, शूद्रक, विशाखा दत्त प्रभृतयः कवयः नाटककाराश्च सुप्रसिद्धाः वर्तन्ते। साहित्यशास्त्रस्य रसवादस्य ध्वनिवादस्य च विचारः मौलिकः, चिन्तनम् अत्यन्त व्यापकम्। साहित्यशास्त्रम् शास्त्रान्तरम् इव परमोपादेयम् शास्त्रम्। वैदिकानां लौकिकानां शास्त्राणां सर्वांगीणतया ज्ञानं तावत् न भवितुम् अर्हति यावत् साहित्यशास्त्रस्य ज्ञानं न वर्तते। वेद वेदांगेषु उतत्वः पश्यन् न ददर्श वाचं, जायेव पत्ये उशति सुवासा, द्वा सुपर्णा सजुजा सखाया इत्यादीनि सन्ति सहस्राणि वाक्यानि। तेषां भावान् न साहित्य शास्त्र अनभिज्ञो ज्ञातुं प्रभवति। शास्त्रस्य अस्य अनेक स्वकीय वैशिष्ट्यं विलोक्य राजशेखरः शास्त्रमिदं वेदांगम् इव मन्यते। उपकारकत्वात् अलङ्कारः सप्तमम् अङ्गम् इति ब्रूते राजशेखरः। स्वकीयायां काव्यमीमांसायां सः लिखते पंचमी साहित्य विद्या। शब्दार्थ काव्य स्वरूप रस गुण रीति दोष ध्वनि भाव अलंकारादीनां विषयाणां निरूपणं प्रतिपादनं वा शास्त्रस्य प्रयोजनम्। रसस्वादनं किंवा सद्यः परनिवृत्तिः इति एतद्हि तज्जीवनस्य प्रमुखं लक्ष्यम् इति साहित्यशास्त्रं प्रतिपादयति। एवं प्रकारेण बहु विषयाः सन्ति। तत्र गणितशास्त्रं कथं भारतीयैः उद्भावितम्, एवं प्रकारेण बहवः विषयाः सन्ति। समयस्तु सञ्जातः एव, अतएव नाधिकं वच्मि। तत्र यदि कदाचित् अवसरः लभ्यते तर्हि तत् षट्षष्टि कला विषये भवतु वा तत्र भारतीय ज्ञान परंपरायां कथं विज्ञानस्य चर्चा भवति, एवं प्रकारेण किमपि कथयिष्यामि। अधुना तु केवलं सर्वेषां भारतीय शास्त्राणां सम्यक् अत्यन्तं तत्र स्वल्पतया संक्षिप्त रूपेण मया उपस्थापितम्। एतदेव उक्त्वा सर्वेभ्यः कृतज्ञतां धन्यवादं च विनिवेदयामि। विशेषतः व्यासश्री परिवारस्य ये सदस्याः सन्ति, ये अध्यक्षाः भवन्ति, शतपथी महाभागाः, बुधेश्वर सरंगी महाभागाः, प्रशांत कुमार महला महाभागाः, सर्वेभ्यः कृतज्ञतां धन्यवादं च विनिवेद्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवन्तः स्वल्पीयसा कालेन महत विषयस्य अत्र उपस्थापनं कृतवन्तः। भारतीय ज्ञान परंपरा भवति अद्वितीया परंपरा। ऋग्वेद कालादेव जीवनस्य नैतिकं समुन्नतिः कथं भवेत् अत्र प्रतिपादितमस्ति। धर्मार्थ काम मुख्यः भवति अत्र अस्य चरमं लक्ष्यं। संपूर्ण व्यक्तित्वस्य विकासः भवति परमं लक्ष्यम् इति भवन्तः उक्तवन्तः। यतोहि तत्र कथितमस्ति सा विद्या जा विमुक्तये।
पुनश्च भवन्तः रामायणं महाभारतं पुराणानि संस्कृतभाषया सर्वाणि रचितानि सन्ति। तत्र मंत्र तंत्र योग विज्ञानं पदार्थ विज्ञानं रसायन विज्ञानं भाषा विज्ञानं सर्वाणि शास्त्राणि तत्र संस्कृत भाषया प्रतिपादितानि सन्ति इति भवन्तः सर्वं सम्यक्तया अत्र उपस्थापितवन्तः। पुनश्च तत्र वेद तत्त्वज्ञः ब्रह्म जानाति। वेद भवति आद्य धर्मशास्त्रः। अस्मिन् प्रसंगे भवन्तः ऋग्वेद ब्राह्मण साहित्यं मंत्र ब्राह्मणयोः कथं वेदनामधेयम् अस्मिन् विषये अत्र भवन्तः उपस्थापितवन्तः। यजुर्वेदः यागयज्ञादीनाम् अत्र वर्णनं विद्यते। तत्र यजुर्वेद द्विधा विभक्तः वर्तते, शुक्ल कृष्ण इति भेदेन। सामवेद गीतिरूपा मन्त्राः तत्र उपनिषद विषये भवन्तः उक्तवन्तः। पराविद्याः भवति उपनिषदः। तत्र प्रस्थानत्रयम् अस्मिन् विषये भवन्तः आलोचितवन्तः। उपनिषद श्रीमद्भगवद्गीता ब्रह्मसूत्रम् अस्मिन् विषये सम्यक् उपस्थापितवन्तः। पुनश्च वेदाङ्गानि वैदिक उत्तरकाले निर्मितानि वेदाङ्गानि अंग्यन्ते नाम ज्ञायन्ते वेदतत्त्वानि इति भवन्तः अत्र व्युत्पत्तिम् उपस्थापितवन्तः। अस्मिन् प्रसंगे शिक्षा वर्णानाम् उच्चारणं कथं करणीयं, कल्प वेदविहित कर्म क्रमानुपूर्वकं प्रतिपादकं शास्त्रम्, अनन्तरं व्याकरणं वेदानां रक्षकत्वात् मुख्यत्वेन अत्र प्रतिपादितमस्ति। मुखं व्याकरणं स्मृतं निरुक्तं निरुच्यते नाम निःशेषण उच्यते इति, अर्थात् वैदिक शब्दानां तत्र निर्वचनम् अत्र विद्यते। वैदिक पदानां व्युत्पत्ति साधकं शास्त्रं भवति निरुक्तं। तत्र छन्दशास्त्र विषये भवन्तः अत्र आलोचितवन्तः। ज्योतिषं काल निर्धारण शास्त्रं भवति ज्योतिष शास्त्रं। तत्र तिथि मास पक्ष निर्धारणं भवति अनेन शास्त्रेण। तत्र अनन्तरं भवन्तः आलोचितवन्तः लौकिक साहित्यं। तत्र दर्शन शास्त्रस्य महत् वैशिष्ट्यं भवन्तः अत्र उपस्थापितवन्तः। किं करणीयं वा किं कर्म किम कर्मेति कवयोप्यत्र महिता श्रीमद्भगवद्गीतातः भवन्तः अत्र उदाहरणम् उपस्थापितवन्तः। तत्र आस्तिक नास्तिक भेदेन कथं भारतीय दर्शनं द्विधा विभक्तम् अस्मिन् विषये भवन्तः आलोचितवन्तः। तत्र मीमांसा नाम धर्मस्य विवेचनं करोति मीमांसा दर्शनम्, अथातो धर्म जिज्ञासा जतो अभ्युदय निश्चयस्य सिद्धिः स धर्म अस्मिन् विषये भवन्तः उक्तवन्तः। स्वर्ग प्राप्तिः वेदस्य प्रामाण्य प्रतिष्ठापनम् अस्य मीमांसा दर्शनस्य परमं चरमं च लक्ष्यम् इति भवन्तः उक्तवन्तः। पुनश्च न्यायशास्त्र विषये प्रवेशद्वारं भारतीय दर्शनस्य। तत्र प्रमाण प्रमेयैः वस्तु परीक्षणं भवति न्यायः। तत्र वैशेषिकं काणादं पाणिनीयं च सर्वशास्त्रोपकारकं कथं भवति। अत्र परमाणुवादः इदानीं तत्र आधुनिक विज्ञानस्य परमाणुवादस्य अत्रैव सूचना वर्तते इति भवन्तः उक्तवन्तः। तत्र सांख्य दर्शन आलोचना प्रसंगे संख्या इत्यत्र ज्ञानपरकम् इति भवन्तः उक्तवन्तः। अत्र पंचविंशति तत्त्वानि सत्कार्यवाद परिणामवादः अस्मिन् विषये अत्र चर्चा वर्तते। द्वैतवादी भवति सांख्यदर्शनम् अस्मिन् विषये भवन्तः आलोचितवन्तः। पुनश्च योगदर्शनं चित्तशुद्धीकरणं भवति योगदर्शनस्य कार्यं। नास्ति योग समं बलम् इति भवन्तः अत्र प्रतिपादितवन्तः। वेदान्त भवति उपनिषद प्रमाणं। तत्र माध्व निर्वाक प्रभृतयः अत्र दार्शनिकाः सन्ति। द्वैत अद्वैत मतम् अत्र प्राधान्येन मतद्वयं वर्णितमस्ति। एतद् अतिरिक्तं यानि मतानि सन्ति तत्र अत्रैव सर्वाणि मतानि अन्तर्भूतानि भवन्ति द्वैतेषु अथवा अद्वैतेषु इति। पुनश्च नास्तिक दर्शन आलोचना प्रसंगे भवन्तः चार्वक दर्शनस्य विषयम् अत्र उपस्थापितवन्तः। यावत् जीवेत् सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् अस्मिन् विषये। पुनश्च बौद्ध दर्शनं नाम दुःखानि कथं विनष्टानि भवेयुः अस्मिन् विषये भवन्तः अत्र बौद्ध दर्शनस्य प्रधान प्रतिपाद्य विषयः इति भवन्तः उक्तवन्तः। जैन दर्शनं तत्र बौद्ध दर्शने चत्वारि आर्यसत्यानि अष्टाङ्गिक मार्गः पुनश्च पिटक ग्रन्थ विषये अपि भवन्तः सम्यक् अत्र उपस्थापितवन्तः। जैन दर्शनम् आचार विचार प्रतिपादकं दर्शनम् इति भवन्तः प्रतिपादितवन्तः। पुनश्च त्रीणि
मुख्य साधनानि अस्मिन् विषये जैनदर्शनस्य विषये भवन्तः अत्र आलोचितवन्तः। स्मृतिशास्त्रं नाम तत्र धर्माणां प्रतिपादकं शास्त्रं, प्राक्तनधर्माणां प्रतिपादकं शास्त्रं स्मृतिशास्त्रम् इति अत्र आलोचितवन्तः। वेद भवति धर्मस्य उत्सः, साधारणधर्म, असाधारणधर्म, विशेषधर्म, आपद्धर्म। आपद्धर्म नाम भावप्रधानम्। अस्मिन् विषये भवन्तः सम्यक्तया उदाहरणमाध्यमेन अत्र उपस्थापितवन्तः। अनन्तरं भवद्भिः आलोचितं पुराणानि। भारतीयसंस्कृतेः मूलाधाराणि भवन्ति पुराणानि। तत्र मद्वयं भद्वयं चैव ब्रत्रयं चतुष्टयम् एवं प्रकारेण 18 पुराणानि नामानि अत्र भवन्तः उपस्थापितानि। अनन्तरम् आलोचितानि भवन्ति महाकाव्यानि। तत्र रामायणं प्रथमं महाकाव्यं। तत्र नीति अर्थशास्त्रस्य विषये, नीतिशास्त्रस्य विषये अपूर्वं सम्मेलनम् अत्र दृश्यते रामायणे। अत्र आयुर्वेदस्य महत्त्वं, विज्ञानस्य वैशिष्ट्यं सर्वम् आलोचनं दृश्यते। तत्र अनन्तरं विशुद्ध भ्रातृप्रेम, मातृस्नेह अस्मिन् विषये अपि चर्चा वर्तते। इति हेतोः रामायणं भवति अस्माकं सदैव स्मरणीयं काव्यम् इति भवन्तः प्रतिपादितवन्तः। अनन्तरं महाभारतविषये भवन्तः आलोचितवन्तः। तत्र अनुपम धर्म धार्मिकग्रन्थः भवति महाभारतं। तत्र विश्वकोशरूपं महाभारतम् इति उच्यते। अत्र न्याय, शिक्षा, चिकित्सा, खगोलविद्या सर्वाः विद्याः अत्र चर्चिताः सन्ति। पुनश्च रसध्वनिवादस्य चर्चा अपि अत्र दृश्यते। यतोहि अद्य अस्माकं समयस्य स्वल्पता आसीत् इति हेतोः भवन्तः समेषां विषयाणां पुङ्खानुपुङ्खतया अत्र न उपस्थापितवन्तः समयस्य अभावात्। यदा कदाचित् पुनः अवसरः आगमिष्यति तर्हि भवन्तः अवश्यमेव अस्माकम् आमन्त्रणं स्वीकृत्य अत्र आगत्य अस्माकं छात्राणां कृते अवश्यमेव ज्ञानवर्धनस्य हेतुः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अत्र ये सर्वे अस्माकं शोधछात्राः, मार्गनिर्देशकाः अत्र उपस्थिताः सन्ति, मन्ये समेषां मनसि इयं धारणा अवश्यमेव आगच्छति जे का नाम भारतीय ज्ञानपरम्परा। अर्थात् भारतीय ज्ञानपरम्परायां के विषयाः सन्ति। तत्र अस्माकं शिक्षानीतौ, राष्ट्रियशिक्षानीतौ भारतीय ज्ञानपरम्परायाः किं वैशिष्ट्यम् अस्मिन् विषये अस्माकम् आधारपुरुषाः अत्र केवलमात्रं सूचना एव सूचनां प्रदत्तवन्तः। इति हेतोः व्यासश्रीपरिवारपक्षतः आचार्याणां चरणकमलयोः प्रणतिततिः विनिवेदयामि। वयं धन्याः। अत्र सर्वे ये उपस्थिताः सन्ति अवश्यमेव तेषाम् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इदानीम् अस्माभिः सह भारतवर्षस्य विभिन्नेषु प्रान्तेषु बहवः विद्वांसः, शोधछात्राः, मार्गनिर्देशकाः संयोजिताः सन्ति। यथा डॉक्टर अरविन्द तिवारी महोदयाः, अस्माकं शोधछात्र आशीष मंडल, अतनु बंदोपाध्याय, बलभद्र करण, तत्र दिल्लीतः माने कार्यक्रमस्य रेकॉर्डिंग प्रभृतिकं कार्यं यः परिचालयति अस्माकं छात्रः विश्वनाथ महातो। तिरुपति विश्वविद्यालयात् श्री ललिताराणी महोदयाः, चंदन महांती, धनंजय भंज महोदयाः, धर्मानंद राउत महोदयाः जे श्री लाल बहादुर शास्त्री संस्कृत विश्वविद्यालयात् अत्र संयोजिताः सन्ति। डॉक्टर गंगाधर मेहर विश्वविद्यालयतः डॉक्टर सुनेली देई महोदयाः, फरीदा मोल्ला, गगनचंद्र दे महोदया, मम ज्येष्ठ भ्रातृकल्पाः गतिकृष्ण पाणिग्राही महोदयाः झारखण्डतः समुपस्थिताः सन्ति। अस्माकम् आचार्याः सभापतयः हरेकृष्ण सत्पति महोदयाः कार्यक्रमस्य प्रारम्भतः इदानीं यावत् अत्र उपस्थिताः सन्ति। हरिश्चंद्र होत्रुपादाः, कुलदीप कुमार महोदयाः दिल्लीतः, केरलतः नारायणन नम्बोदरी महोदयाः, तत्र ननिहाल गौतम महोदयाः ते अपि अस्माकं नियमित श्रोतारः अत्र आगत्य ते विषयमपि उपस्थापितवन्तः। प्रोफेसर सत्यनारायण आचार्य महोदया जे संस्कृत एक्सप्रेस रूपेण ख्याताः सन्ति। रुणिमा शर्मा महोदयाः असमतः अस्माकम् अस्य कार्यक्रमस्य निर्देशकाः भवन्ति। उमाकान्त पण्डा महोदयाः अत्र सर्वे उपस्थिताः सन्ति। इति हेतोः व्यासश्री परिवारपक्षतः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं साधुवादं, कृतज्ञतां, धन्यवादं च विनिवेदयामि।
आगामिनी भानुवासरे कः कार्यक्रमः भविष्यति यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् समन्वयकान् बुद्धेश्वर षडङ्गी महोदयान् कृपया सूचयन्तु इति। प्रशांत महला महोदयः अद्य वस्तुतः भारतीय ज्ञान विज्ञान परम्परायाः बीजवपनं बीजभाषण माध्यमेन एव सञ्जातम्। अयमेव बीजविशेषः क्रमशः विस्तारितः भविष्यति। यदा विस्तारितः स्यात् तदा महान् कल्पद्रुमरूपेण एव परिणमितः स्यात्। तस्मिन् समये भारतीय ज्ञान विज्ञान प्रजुक्ति विद्या परंपरायाः प्रकृतं चित्रम् अस्माभिः अस्तु आचार्याणां शक्यते। एतदर्थं पाढी महोदयाः धन्यवादाः येन जैः बीजवपनं बीजवपनमद्य कृतम्। धन्यवादाः। प्रणामः आचार्य। अस्तु अस्माभिः तु आचार्याणां मुखारविन्दात् एव इदानीं श्रुतवन्तः यद् बीजवपनम् अस्माभिः कृतम्। इदानीं तु वृक्षस्य पल्लवनं स्यात्। तेन शतव्याख्यानानाम् उपस्थापनेन अवश्यमेव भारतवर्षस्य यत् अमूल्या सम्पद् वर्तते तस्याः साहाय्येन भारतवर्षं विश्वगुरुत्वं प्राप्स्यति नास्ति सन्देहस्य अवसर। अत्र केनापि एकः प्रश्नः पृष्टः यत् राष्ट्रीय शिक्षानीतेः इम्प्लिमेशन् भविष्यति न वा इति। वस्तुतः पश्यन्तु इदानीं सेण्ट्रल् संस्कृत यूनिवर्सिटी राष्ट्रीय शिक्षानीतिं पूर्णतया एव इम्प्लिमेशन् कृतम्। अन्येपि विश्वविद्यालय केन्द्रीय विश्वविद्यालयाः सर्वे एव तत्र इम्प्लिमेशन् कर्तुम् इदानीं तु कार्यं कुर्वन्ति, केचित् तु कुर्वन्ति एव। अतः परवर्तिनि पर्याये अस्माकं CBSE पक्षतः भवतु अथवा माध्यमिक शिक्षा बोर्ड पक्षतः भवतु एव राष्ट्रीय शिक्षानीतेः अवश्यमेव इम्प्लिमेशन् अचिरात् भविष्यति नास्त्यत्र सन्देहस्य अवसरः। अतएव भारतीय शिक्षानीति अनुसारेण यस्माकं भारतीय यानि शास्त्राणि सन्ति तेषां शास्त्राणां सम्यक् अध्ययनम् इदानीम् अपेक्ष्यते। आगामिनि पर्याये अस्माकं तु कार्यक्रमस्य पल्लवनं स्यात्। तस्मिन् विषये वयं तावत् वदिष्यामः। प्रायशः सर्वेषु शास्त्रेषु वेदं मुररीकृत्य दर्शनं मुररीकृत्य संस्कृतशास्त्रं मुररीकृत्य अर्थशास्त्रं मुररीकृत्य एव व्याख्यानं स्यात्। अत्र विशेषतया एव रिसर्च गवेषणात्मकम् एव पर्यालोचनं भविष्यति। अतः अनुरुन्धे सर्वे आगच्छन्तु। तेन अस्माकम् उपकारः स्यात्, देशस्यपि समृद्धिः स्यात्। इदानीं शान्तिपाठस्य कालः। अहम् अनुरुन्धे उमाकान्तपण्डावर्या शान्तिमन्त्रम् उपस्थापयन्तु। नमो नमः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षम शांति, पृथ्वी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्मा शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थम् इदानीं तु शान्तिमन्त्रम् उपस्थापयामः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। परिसरे अहमस्मि। अद्य तु कोलकातां प्रति गच्छामि। एतदेव सर्वेषां कृते एव मङ्गलाय भवतु इति
विचिन्त्य विरमामः। अस्तु, धन्यवादः। धन्यवादः। नमो नमः।